श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे पञ्चसप्ततितमः सर्गः। शूद्रमुन्यन्वेषणम्। नारदस्य तु तद्वाक्यं श्रुत्वामृतमयं तदा प्रहर्षम् अतुलं लेभे लक्ष्मणं चेदमब्रवीत्। गच्छ सौम्य द्विजश्रेष्ठं समाश्वासय सुव्रतं बालस्य तु शरीरं ततो तैलद्रोण्यां निधापय। गन्धैश्च परमोदारैः तैलैश्चापि सुगन्धिभिः यथा न क्षीयते बालः तथा सौम्य विधीयताम्। यथा शरीरो बालस्य गुप्तः संशिष्टकर्मणः विपत्तिः परिभेदो वा न भवेच्च तथा कुरु। एवमादिश्य काकुत्स्थः लक्ष्मणं शुभलक्षणं मनसा पुष्पकं दध्यौ आगच्छेति महायशाः। इंगितं स तु विज्ञाय पुष्पको हेमभूषितः आजगाम मुहूर्तेन समीपं राघवस्य वै। सोऽब्रवीत् प्रणतो भूत्वा अयमस्मि नराधिपा वस्यस्तव महाबाहो किङ्करः समुपस्थितः। भाषितं रुचिरं श्रुत्वा पुष्पकस्य नराधिपः अभिवाद्य महर्षींस्तान् विमानं सोऽध्यरोहत। धनुर्गृहीत्वा तूणी च खड्गं च रुचिरप्रभं निक्षिप्य नगरे वीरौ सौमित्रिभरतावुभौ। प्रायात् प्रतीचीं हरितं विचिन्वंश्च ततस्ततः उत्तराम् अगमत् श्रीमान् दिशं हिमवतावृताम्। अपश्यमानस्तत्रापि स्वल्पमप्यथ दुष्कृतं पूर्वामपि दिशं सर्वाम् अथापश्यन्नराधिपः। प्रविशुद्धसमाचाराम् आदर्शतलनिर्मलाम् पुष्पकस्थो महाबाहुः तदा पश्यन्नराधिपः। दक्षिणां दिशमाक्रामत् ततो राजर्षिनन्दनः शैवलस्योत्तरे पार्श्वे ददर्श सुमहत् सरः। तस्मिन् सरसि तप्यन्तं तापसं सुमहत् तपः ददर्श राघवः श्रीमान् लम्बमानमधोमुखम्। राघवस्तमुपागम्य तप्यन्तं तप उत्तमम् उवाच स तदा वाक्यं धन्यस्त्वमसि सुव्रता। कस्यां योन्यां तपोवृद्धा वर्धसे दृढविक्रम कौतूहलात् त्वां पृच्छामि रामो दाशरथिर्ह्यहम्। कोऽर्थो मनीषितस्तुभ्यं स्वर्गलाभः परोऽथवा
वराश्रयो यदर्थं त्वं तपस्यसि सुदुष्करम् यमाश्रित्य तपस्तप्तं श्रोतुम् इच्छामि तापसा ब्राह्मणो वासि भद्रन्ते क्षत्रियो वासि दुर्जयः वैश्यस्तृतीयवर्णो वा शूद्रो वा सत्यवाग्भव इत्येवमुक्तः स नराधिपेन ह्यवाक्षिरादाशरथाय तस्मै उवाच जातिं नृपपुङ्गवाय यत्कारणे चैव तपः प्रयत्नः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 75तमः सर्गः।